ष्मी ललितास्तोत्रम् ध्यानं चक्राकारं महातेजः तन्मध्ये परमेश्वरी जगन्माता जीवधात्री नारायणी परमेश्वरी व्योह तेजोमयी ब्रह्मनन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षु दण्डा पद्ममालालसत्करां दृष्ट्वा ताम् ो मुहुर्देवाः प्रणे मुर्विगतज्वराः तुष्टु श्रीमहालक्ष्मी ललितां वैष्णवीं परां श्रीदेव्याचाः जय लक्ष्मी जगन्माता जय लक्ष्मी परात्परे जय कल्याण निलये जय कलात्मिके जय ब्राह्मी महालक्ष्मी नारायणी शांते जय ललिते रमे जय श्री विजये श्री देवी जय दिवे नमः नम सहस्रशीर्ष्याय सहस्रानन लोचने नम सहस्र हज पंकजशोभिते पंकज शोभि तरे लक्ष्मी महतोपि महीयसी अतुल स्मृत पादोंतलवासातल कटिस्थे चुकक्षुस्ते पृथिवी माता पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं स्वस्थेस्तुर्कदहना दिशः कर्णाभुः सुराः मरुतस्तु तवोच्छासा वाचस्ते श्रुतयो मताः लोकरचना सखाते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरु सुहा घनास्ते वै तारका कुसुमा ते धर्माध्या बाहवस्ते कालाध्या हेतस्थवा यमाश्च नियमाश्चा करपाद नखास्तवा स्तनो स्वाहा स्वधाकार सर्वजीवन दुग्धद प्राणायाम श्वासो रसना सरस्वती महीहास्ते जंगरूहा प्रभातम वसनम तवा आदौ दया खिलाप्रजाः हृत्स्वात्वं व्यापिने लक्ष्मी मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणे प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः सर्वशक्त्यै सर्वधात्रे महालक्ष्म्यै नमो नमः या सज्ज विराजं च ततोजं विश्वमीश्वरं रुदं तथा सुराग्रयश्च तस्मै लक्ष्म्यै नमो नमः त्रिगुणायै निर्गुणायै हरिण्यैते नमो नमः जगन्मात्रै नमो नयै सर्वविद्याभरायै नमो नमः जयालला लला रमा रमातन्यै नमो नमः पद्मावतीरमाहंसि सुगुणा सुगुणाज्ञायै श्रिया सुगुणाज्ञास्त्रि नाम स्तुता प्रसन्न नैव छन्दया मास सव, संवर्धितैः सौन्दरैः

श्रीलक्ष्मीनारायणसंहितायां देव सङ्घकृता श्रीमहालक्ष्मी ललितास्तोत्रं सम्पूर्णः